अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे आदौ प्रमुखाः वार्ताः। अद्य प्रभृति आरभ्यमाणाय रायसीनासंवादाय नवदिल्लीं सम्प्राप्ताः अनेकदेशानां विदेशमन्त्रिणः। प्रधानमन्त्री नरेन्द्रमोदी अथ न्यूजीलैण्डदेशस्य प्रधानमन्त्री च कुर्यातां सम्मेलनविशेषस्य एतस्य उद्घाटनम्। अत्रत्य विषयः अस्ति कालचक्रं, जनाः, शान्तिः, ग्रहः च इति। प्रधानमन्त्री नरेन्द्र मोदी अथ न्यूजीलैण्ड देशस्य प्रधानमन्त्री क्रिस्टोफर लक्सन इत्येषः च अद्य महत्त्वपूर्णविषयेषु कुर्यातां संवादम्। अनेकसहमतिपत्रेषु हस्ताक्षरणम् अद्य जायेत। संसदः अर्थसङ्कल्पसत्रावधौ अद्य राज्यसभायां मणिपुरराज्यस्य अर्थसङ्कल्पप्रस्तुतिविषये लोकसभायां च रेल विभागेन सम्बद्धे अनुदानयाचनाविषये स्यात् चर्चा। एकं राष्ट्रम् एकं निर्वाचनम् इत्येतस्मिन् विषये संयुक्तसंसदीयकार्यसमितेः महत्त्वपूर्णम् उपवेशनम् अद्य। विधिविशेषज्ञाः उपस्थापयेयुः सम्बद्धे विधेयके स्वविचारान्। अथ इंटरनेशनल मास्टर्स लीग इत्येतां संन्यस्त क्रिकेट क्रीडकानां 20-20 प्रारूपान्वितां प्रतियोगितां विजितवत् भारतीयं दलम्। सचिन तेंदुलकरस्य नेतृत्वे वेस्ट इंडीज दलं 6 क्रीडकरक्षा पुरस्सरं पराजितम्। साम्प्रतं वार्ताः विस्तृतीकृताः। अद्य प्रभृति नवदिल्ल्यां रायसीनासंवाद इत्येतस्य 10मं संस्करणम् आरभते। वैश्विकपटले राजनीतिः अर्थशास्त्रं च इति विषयद्वयम् आश्रित्य भारतस्य प्रमुखसम्मेलनभूतम् एतत् समायोजनमस्ति। एतस्य आयोजनम् अद्य प्रभृति परश्वः यावत् भवेत्। तावत् प्रधानमन्त्री नरेन्द्र मोदी न्यूजीलैण्ड देशस्य प्रधानमन्त्री लक्सन इत्येषः च संयुक्तरूपेण एतस्य उद्घाटनं कुर्याताम्। ध्यातव्यमस्ति यद् अत्र 18 देशानां विदेशमन्त्रिणः, वैश्विकसमवायानां च शीर्षाधिकारिणः, विदेशनीतिविशेषज्ञाः च अनेके भागं गृह्णीयुः। प्रधानमन्त्री नरेन्द्र मोदी अथ न्यूजीलैण्ड देशस्य प्रधानमन्त्री क्रिस्टोफर लक्सन इत्येषः च अद्य महत्त्वपूर्णविषयेषु संवादं कुर्याताम्। ध्यातव्यमस्ति यत् प्रधानमन्त्रिपदसम्भालनानन्तरं न्यूजीलैण्ड देशस्य प्रधानमन्त्री स्वके प्रथमे भारतप्रवासे अस्ति। तावत् प्रधानमन्त्रिभ्यां द्वाभ्याम् अनेकसहमतिपत्रेषु अद्य हस्ताक्षरणं क्रियेत इति विशेषः। संसदः अर्थसङ्कल्पसत्रावधौ अद्य राज्यसभायां मणिपुरराज्यस्य अर्थसङ्कल्पप्रस्तुतिविषये अथ लोकसभायां रेल विभागेन सम्बद्धे अनुदानयाचनाविषये चर्चा स्यात्। प्रधानमन्त्री नरेन्द्र मोदी साक्षात्काराङ्केन लेक्स फ्रीडमैन इत्येतेन सह साधिते संवादे अनेक विषयान् आश्रित्य चर्चां वहितवान्। एतस्मिन् संवादे प्रधानमन्त्री भारतस्य विकासगाथां, वैश्विकपटले भारतस्य समुपस्थितिं समेत्य स्वबाल्यकालात् हिमालये व्यतीतानि वर्षाणि, निर्धनता इत्यादि विषयेषु च सविस्तरं संवादं साधितवान्। तेन बहुषु विषयेषु स्वविचाराः उपस्थापिताः। एतस्मिन्नेव क्रमे असौ कृत्रिमबुद्धिमत्ता क्षेत्रस्य विषये अपि तत्र कथितवान् यत् भारतम् अत्र प्रवर्धमानमस्ति इति। एक बात आप शायद ज़्यादा लगेगी और हो सकता है किसी को बुरा भी लगे, लेकिन जब आपने पूछा है तो अभी मेरे मन में से निकल रहा है, मैं कहना चाहता हूँ। दुनिया एआई के लिए कुछ भी कर ले, भारत के बिना एआई अधूरा है। बहुत जिम्मेवार स्टेटमेंट मैं कर रहा हूँ। मुझे लगता है देखिए, एआई डेवलपमेंट एक कोलैबोरेशन है। यहाँ हर कोई एक दूसरे को अपने एक्सपीरियंस और लर्निंग से सपोर्ट कर सकता है। और इंडिया सिर्फ इसका मॉडल नहीं बना रहा, बल्कि स्पेसिफिक यूज केसेस से के हिसाब से एआई बेस्ड एप्लीकेशंस को भी डेवलप कर रहा है।
आरबीआई इत्येषः विशिष्टः वित्तकोषः लण्डन् नगरस्य केन्द्रीयवित्तकोषपक्षतः एतद्वर्षार्थं डिजिटल ट्रान्स्फार्मेशन् अवार्ड् इत्येतदर्थम् अर्थात् आङ्किकीयपरिवर्तनपुरस्कारार्थं चितः अस्ति। आरबीआई इत्येषः वित्तकोषविशेषः आन्तरिकविकासकदलेन विकसितप्रवाहसारथीप्रणाली इत्येतादृशानां स्वविशिष्टोपक्रमाणां कारणात् सम्मान्यते। आरबीआई इत्येतत् पक्षतः एक्स इत्याख्ये सामाजिकान्तर्जालफलके स्वलेखायां सम्बद्धा सूचना एषा प्रदत्ता अस्ति। पुरस्कारसमित्या तावत् एतत् प्रकाशितं यत् एतैः आङ्किकीयैः उपक्रमैः करगदाधृतप्रस्तुतिः उपयोगक्रमे कथं न्यूनीकृता अस्ति अथ यद्द्वारा च आरबीआई इत्येतस्य आन्तरिकबाह्यप्रक्रियासु अत्यन्तविशेषपरिवर्तनं जातम्। ज्ञातव्यमस्ति यत् आरबीआई इत्येतस्य सूचनाप्रविधिविभागीयप्रभारिणः मुख्यमहाप्रबन्धकस्य शैलेन्द्र त्रिवेदिनः नेतृत्वे विशिष्टं प्रणालीद्वयं सज्जीकृतमस्ति इति। रामनगर्याम् अयोध्यायां दक्षिणकोरियादेशस्य 78 नागरिकाणां प्रतिनिधिमण्डलम् अचिरादेव यात्रां सम्पादितवान्। प्रतिनिधिमण्डलीयाः एते सदस्याः द्विदिवसीययात्राक्रमे राममन्दिरं सम्प्राप्य अयोध्यावासिभ्यः शुभकामनाः अपि व्याहृतवन्तः। दक्षिणकोरियादेशस्य कारकवंशस्य प्रतिनिधयः स्वसांस्कृतिकमूलानि स्मर्तुं नूतनघट्टस्थिते रानी हियो इत्याख्यस्य स्मारकोद्यानस्य अपि यात्रां विहितवन्तः। कोरियादेशस्य किंवदन्त्यनुसारेण अयोध्यायाः राजकुमारी सूरीरत्ना इत्यसौ प्रायः 200 वर्षपूर्वं नौकया समुद्रमार्गेण गत्वा राजानं किं सुरो इत्येतं परिणीतवती। वस्तुतः राज्ञा सुरो इत्येतेन उत्तरेशियावर्तिनि देशे गयासाम्राज्यस्य स्थापना विहिता आसीत्। तावत् राजकुमार्याः सूरीरत्नायाः नाम तत्र राज्ञी हियो ह्वाङ्ग् ओक् इति अभवत्। एतदपि ज्ञातव्यं तथ्यं यत् दक्षिणकोरियादेशे प्रायः 60 लक्षं जनाः सूरीरत्नायाः वंशजाः मन्यन्ते। अयोध्या च तेषां मातृगृहम् इति प्रोच्यते। ये लोग अपने आप को भारत से, विशेष रूप से अयोध्या से जो राजकुमारी वहाँ ब्याही थी उसका वंश बताते हैं और इसलिए इनके पास 2000 साल की इनकी वंशावली भी है। ये अपने आप को जो वंश है इनका, इसको गराक वंश मानते हैं, गराक। तो ये गराक वंश जो है, गोत्र जो है, उनके ये पूरे लोग हैं, इनकी एसोसिएशन है और ये अपने आप को भारत से जोड़ते हैं। और ये कोरोना तक हर साल आते थे और इस स्मारक पे अपने पूर्वजों का स्मरण करते थे, अपनी पद्धति के अनुसार कुछ पूजा करते थे। अभी इनको भारत की जनता ने, भारत सरकार ने पुनः बुलाया है, तो ये लोग इस साल से आने का उन्होंने प्रण लिया है। केन्द्रीय संस्कृत विश्वविद्यालयस्य शोधप्रकाशनविभागः विमानशास्त्राधृतानां ग्रन्थानां प्रकाशनेन सह सरलसंस्कृतसमुन्नयनाय नवीनबालसाहित्यप्रणयनदिशि अपि विशेषतः प्रयासरतः अस्ति। विश्वविद्यालयस्य एतस्य शोधप्रकाशनविभागीयः संयुक्तनिदेशकः एतस्मिन् विषये विशिष्य संसूचितवान्। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रकाशनविभागपक्षतः गते वर्षे अर्थात 25-2000तमे ईशावर्षे 75 ग्रन्थानां प्रकाशनम् अभूत्। अधुना 30 संख्यकानां ग्रन्थानां प्रकाशनप्रक्रिया प्रचलति। आगामिनि नाम प्रवर्तमाने वर्षे प्रायः 100 ग्रन्थाः सन्ति प्रस्ताविताः। महर्षेः भारद्वाजस्य यद् विमानशास्त्रमस्ति तस्य किञ्चित् नवीनं संस्करणं हिन्दी आङ्ग्लभाषाभ्याम् अनुदितं प्रकाशयिष्यमाणं वर्तते। तथा च बालसाहित्यग्रन्थमाला इत्यपि एका काचित् प्रस्ताविता वर्तते, यत्र बालानां कृते सरलसंस्कृतभाषया निबद्धानां ग्रन्थानां प्रकाशनं भविष्यति। आदौ संस्कृतबालकथा मञ्जुषा इति, तथा भगवान् परशुरामः इति, वाल्मीकिः इति, व्यासः इति तेषां चरित्रमादाय बालानां कृते ग्रन्थमाला विशिष्य प्रकाशयिष्यमाणः वर्तते। प्रोफेसर सुज्ञानकुमार महान्तिवर्यः विशदितवान् यद् एतत् सर्वम् अतिरिच्य खगोलशास्त्राधृतानां ग्रन्थानां प्रकाशनेन अपि सह केन्द्रीयसंस्कृतविश्वविद्यालयः भारतीयज्ञानपरम्परावैभवं दिवसेषु एतेषु विशेषतः परिपोषयति। अथ पुस्तकप्रकाशनोपक्रमेण च एतत् जनसमक्षम् आनेष्यति इति। अत्र अमृत महोत्सव ग्रन्थमालायां हिमाचलप्रदेशस्य सांस्कृतिकं रिक्थं प्रति संस्कृतस्य योगदानं
कथम् अस्माकं संस्कृतं प्रति हिमाचलप्रदेशस्य किं योगदानं तस्य विशेषतया अत्र अस्मिन् ग्रन्थे उल्लेखः वर्तते। एवं प्रकारेण महासलिलं पश्यन्तु, अत्र भारतीय गणितज्योतिषस्य अयं ग्रन्थः महासलिलमिति, अयं विशिष्टग्रन्थः सद्यः प्रकाशितः। तथा च संगीतशास्त्रम् अधिकृत्य अपि ग्रन्थाः अस्माभिः प्रकाश्यन्ते। सद्यः संगीतचन्द्रः इति लण्डन् देशे वर्तते, डॉक्टर रागत सुधा बिञ्जमुरी तया सम्पादिता इयं तत्र पुस्तिका, अयं ग्रन्थः संगीतचन्द्रः सद्य एव तत्र आङ्ग्लभाषया अनुदितः प्रकाशितः। एवं प्रकारेण बहुविधाः ग्रन्थाः अस्माभिः प्रकाश्यन्ते। पाकिस्तानदेशस्य बलूचिस्तानप्रान्ते 5 दिवसाभ्यन्तरे पुनरपि प्रबला आक्रमणपरा घटना जाता। BLA अर्थात् बलूचिस्तान लिबरेशन आर्मी इत्याख्या स्वातन्त्र्यसैन्यवाहिनी गतदिने पाकिस्तानसैन्यसमूहम् अभिलक्ष्य आत्मघात्याक्रमणं विहितवती। तदनुसारेण 90 संख्याकाः पाकिस्तानसैनिकाः मारिताः। अवधेयास्पदमेतत् यत् पाकिस्ताने एकस्य रेलयानस्य अपि बद्धीकरणम् अचिरादेव जातमासीत्, यत्र 200तः अधिकाः जनाः मृताः इति सबलमुच्यते। यद्यपि आक्रमणघटनाद्वये एव पाकिस्तानसेना बलूचिस्तान स्वातन्त्र्यसैन्यवाहिन्याः वक्तव्यम् अर्धसत्यं प्रतिपादितवती। वस्तुतः बलूचिस्तानप्रान्तः पाकिस्तानदेशात् पृथक् भूत्वा स्वतन्त्रदेशः भवितुमिच्छति, अत एव एवं संघर्षवृत्तं मध्ये मध्ये जायते। अल्पसंख्याकैः सह दुराचारकारणात् अचिरादेव पाकिस्तानं पुनरपि वार्ता प्रकाशे आगतं। तत्र संयुक्तराज्यामेरिकादेशे तत्रत्याः कांग्रेस् सम्बद्धाः सदस्याः अन्ये च पाकिस्ताने हिन्दूख्रिष्टाल्पसंख्याकानाम् उत्पीडनविषये कार्यक्रमम् आयोजितवन्तः, यत्र पाकिस्ताने अल्पसंख्याकान् आलक्ष्य मानवाधिकारोल्लङ्घनघटनाः विरुध्य संयुक्तराज्यामेरिकीयं प्रशासनं कठोराचरणार्थं प्रार्थितम् अभवत्। इंटरनेशनल मास्टर्स लीग इत्येतां सन्यस्त क्रिकेट क्रीडकानां 20-20 प्रारूपान्वितां प्रतियोगितां भारतीयं दलं विजितवत्। सचिन तेंदुलकरस्य नेतृत्वे वेस्ट इंडीज दलं 6 क्रीडकरक्षा पुरस्सरं भारतीयदलेन पराजितम्। 49,100 धावनाङ्करूपं लक्ष्यमनुसरता भारतार्थम् अम्बाती रायुडुः 74 धावनाङ्कान् अथ दलनायकः सचिन तेंदुलकरः च 25 धावनाङ्कान् समर्ज्य भारताय विजयं सरलं कारितवन्तौ। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।